अभिवृद्ध्यार्थं सिद्ध्यार्थं पूजितेयं सुरासुरैः सर्वविघ्न विनाशाय श्रीगणाधिपतये नमः। ओम श्री महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमा महेश्वराभ्यां नमः। सचिपुरंधराभ्यां नमः। आत्मदेवताभिर्नमः। कुलदेवताभिर्नमः। इष्टदेवताभिर्नमः। स्थानदेवताभिर्नमः। वास्तुदेवताभिर्नमः। ओम वास्तु देवास्मि देवाय नमः। मातृपितृ चरणकमलेभिर्नमः। इदं प्रधान देवता श्री लक्ष्मीनारायणाय नमो नमः। ଏଇଠି ପକେଇ ନମସ୍କାର କର। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्र बलं तदेव विद्या बलं दैव बलं तदेव लक्ष्मीपते ते जुगां स्मरामि।